अथ श्रीकृष्णावधूतपण्डितविरचिते श्रीराघवेन्द्रतन्त्रे द्वितीयपटलम्। अथ मन्त्रविधिं वक्ष्ये राघवेन्द्रार्यसद्गुरोः। जपेन यस्य मन्त्रस्य गुरुरिष्टं प्रयच्छति। हरोरुष्टे गुरुस्त्राता गुरौरुष्टे न कश्चन। गुरौ तुष्टे हरिस्तुष्टो गुरुद्वारा विमुक्तिदः। उत्तमादुत्तमा सिद्धिः धर्ममोक्षादिषु स्फुटम्। तत्तस्मादुत्तमाचार्ये लब्धे नातो वरं व्रजेत्। एकस्य शिष्यतां प्राप्य न तदाज्ञां विना समम्। अवरं वा व्रजेदुच्चगुणश्चेन्नैव तुष्यति। नराणां स्थूलदृष्टीनां शास्त्रज्ञानाधिका स्वतः। तदनुग्रहाच्च या विद्या स्वरूपोद्धारिणी भवेत्। गुरुप्रसादो बलवान् प्रसादात् श्रीहरेरपि। अनुपासितोऽपि भगवान् प्रसन्नो येन मुक्तिदः। यस्तारतम्यवेत्ता स्यात् गुरूणां देवतास्वपि। भक्तिमान् गुरुदेवेषु तद्भक्तेषु च सिद्ध्यति। अवज्ञाता गुरूणां च देवतानां न सिद्ध्यति। प्रयाति च तमो घोरम् इत्यादि बहुवाक्यतः। गुरोरनुग्रहं मुख्यं सम्प्राप्य सुखवान् भवेत्। अतो भूलोकमध्येऽस्मिन् प्रत्यक्षफलदायिनः। राघवेन्द्रगुरोः स्तोत्रं मन्त्रं कवचमुच्यते। अप्पणार्येण कथितं लोकानुग्रहकाङ्क्षया। लक्ष्मीः सदीर्घाग्निघर्मौ साधरोष्ठाम्बरामृतम्। दत्तो वायुश्च हृदयं मनुरष्टाक्षरो गुरोः। विना तु हृदयं षड्भिः वर्णैरङ्गमुदाहृतम्। द्विरावृत्तैः मन्त्रपदैः षडङ्गान्यथवा विदुः। तैरेव तु द्विरावृत्तैः क्रमवित्क्रमतोऽथवा। तप्तकाञ्चनसङ्काशम् अक्षमालां कमण्डलुम्। दोर्भ्यां दधानं काषाय वसनं राममानसम्। योगीन्द्रतीर्थवन्द्याङ्घ्रिं तुलसीदामवक्षसम्। ज्ञानभक्तितपःपूर्णं ध्यायेत् सर्वार्थसिद्धये। मन्त्रेणैव प्रकर्तव्यं दिशां बन्धश्च मोचनम्। लक्षाण्यष्टौ द्वादश वा पुरश्चर्यापरो जपेत्। अन्यो वाष्टोत्तरशतं सहस्रं प्रत्यहं जपेत्। कृताकृतं च होमादि परस्त्रीविमुखो भवेत्। ब्राह्मणाराधनं मुख्यं यथाशक्तिर्णं विना। अङ्गन्यासे द्वितीये तु ध्यानं वक्ष्यामि सद्गुरोः। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत्। देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात्। न्यासे तृतीये ध्यानं तु पूजापटलमुच्यते। अग्निः सदीर्घबिन्दुश्चेत् मनुरेकाक्षरोऽपरः। षड्दीर्घस्वरयुक्तेन तेनैव स्यात् षडङ्गकम्। निचृद्गायत्रिकानुष्टुप् छन्दसि ये तदाद्ययोः। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वयभक्तिमद्भ्यः। अघाद्रिसम्भेदनदृष्टिवज्रः क्षमा सुरेन्द्रोऽवतु मां सदायम्। इमौ मन्त्रौ मन्त्रराजौ मुख्यौ आपन्निवारकौ। जयप्रदौ च वाक्सिद्धिप्रदौ पुत्रादिकप्रदौ। कलौ प्रत्यक्षफलदौ शीघ्रमेव धनप्रदौ। ऋणापहारकौ राजचोरपीडादिशामकौ। जनानुरागी लोकैश्च पूज्यो भवति जापकः। ज्ञानवान् वाक्पटुर्दैवशाली दीर्घायुरुत्तमः। क्षेमवान् कविताशास्त्रगोष्ठीषु च विचक्षणः। बलवान् रूपसम्पन्नो निर्मलात्मा सुभक्तिमान्। कलत्रपुत्रबन्धूनाम् आनुकूल्यं च विन्दति।
शत्रुवश्यं भवेत्तस्य सर्वसौभाग्यवर्धनं वेदान्तपारगः कीर्तिसम्पन्नः सुदयान्वितः शान्तक्रोधो निर्मलात्मा सर्वदेवप्रियो भवेत् वैराग्यवान् महात्यागी भोगी धर्मविचक्षणः कन्यां लक्षणसम्पन्नां प्राप्नोति श्रियमुत्तमम् किमत्र बहुनोक्तेन गुरुराजकृपाबलात् स भवेत् सिद्धसङ्कल्पः सर्वरोगविवर्जितः भगवद्ज्ञानभक्तिभ्यां भुक्तिं मुक्तिं च विन्दति स्नात्वा नित्याह्निकं कृत्वा वृन्दावनगतं गुरुम् अथवा पादुकायां च यन्त्रे वा वाहयन् जले अप्पणार्यकृतस्तुत्या स्नापयित्वा शुचिस्थिरः जपेत् पश्चात् अप्पणार्यनाममन्त्रं जपेद्यथा श्री अप्पणार्याय नमः इत्थमष्टाक्षरो मनुः श्रीराघवेन्द्रगुरुवङ्घ्रि संसक्तधिषणाग्रणीः अप्पणार्यगुरुर्भूयात् अस्मदिष्टार्थसिद्धये अङ्गन्यासादिनास्यास्ति शतं वा दश वा जपेत् मालादिगासनादीनि प्रसिद्धान्येव लोकतः अनेन गुरुराजस्य मन्त्रः शीघ्रेण सिद्ध्यति राम्बीजं विलिखेत् पूर्वं त्रिकोणं त्वेकरेखया वर्तुलं वेष्टयित्वाथ पद्ममष्टदलं लिखेत् तद्दलेषु क्रमान् मन्त्रवर्णानि विलिखेत् बुधः रेखाभ्यां भूपुरं द्वाभ्याम् अष्टदिक्षु श्रियं लिखेत् त्रिभिरावरणैर्युक्तं पूजायन्त्रमिदं गुरोः साध्यार्णान् विलिखेत् धार्ये त्रिकोणे बीजसम्पुटे एवं मन्त्रेण यन्त्रेण गुरुराजप्रसादजैः मनोरथैः समृद्धः स्यात् अनेके सन्ति साक्षिणः स्वानुभूतं चाह साक्षात् अवधूतो गुरोः सुतः सततविमलगात्रं सद्गुणानाममत्रं दुरिततृणलवित्रं दुर्मतध्वान्तमित्रं भजकबरबहित्रं मामकप्राणमित्रं गुरुमतुलचरित्रं नौमि मां पातु मित्रम् इति श्रीकृष्णावधूतपण्डितकृतौ श्रीराघवेन्द्रतन्त्रे मन्त्रानुवर्णनं नाम द्वितीयपटलं समाप्तं। श्रीमध्वेशार्पणमस्तु।